प्राजापत्यवर्च्या प्राजापत्यचर्चा वल्मीकवभायामवनयाद प्राजापत्यो वै वल्मीकः यज्ञप्रजापतिः प्रजापताव्ययज्ञं प्रतिष्ठामयति भूरित्याह भूतो वै प्रजापतिः भूतिमेवोपैति तत्कृत्वा अन्यान् दुक्त्वा पुनर्होतव्यम् शैवदप्रायस्सुक्तिः यत्कीडावपन्नेन जुहुयात् अप्रजा अपसूर्यजमानः स्यात् यदनायदने निनयेत् अनायदनः स्यात् मध्यमेन पर्णेन द्यावा पृथिव्य यच्छान्तपर्दि निनयेत् द्यावा पृथिव्योरेवैनत्प्रतिष्ठापयति तत्कृत्वा अन्या दुक्त्वा पुनर्होतव्यम् सैव तदप्रायस्सिद्धिः यदववृट्टेन जुहुयात् अपरूपमस्यात् मञ्चायेत क्रीडासो वा स्यात् दर्शशो वा यत्प्रेयेयात् यज्ञं विच्छिन्यात् स जुहुयात् मित्रो जनान् कल्पयति प्रजानान् मित्रो दातार पृथिवीमुदध्यां मित्रकृष्टिरनिमिषाभिषष्टे सत्याय हव्यं घृतवञ्जुहोतेति मित्रेणैवैनत्कल्पयति तत्कृत्वा अन्यां दुक्त्वा पुनर्होतव्यम् सैव तदप्रायस्सिद्धिः यत्पूर्वस्यात्माहुद्याहुं हुतायामुत्तराहुतिस्कन्देत् द्विपाद्वि पशुवर्यजमानो वृत्येत यदुत्तरस्यापि जुहुयात् चतुष्पाद्वि पशुवर्यजमानो वृत्येत यत्र वेतवनस्पते देवानां गुह्यानां माने तत्र हव्यानि गामयेति वानस्पत्यञ्चा समितमादाय तूष्णीमेव पुनः जुहुयात् वनस्पतिनैव यज्ञस्यार्तान् चाकुदीपिदादार तत्कृत्वा अन्यान् दुक्त्वा पुनर्होतव्यम् सैव तदप्रायस्सिद्धिः यत्पुरा प्रयाजेऽप्यप्राङ्गारस्कन्धात् अत्वर्यवे च यजमानाय चागृह् स्यात् यद्दक्षिणा ब्रह्मणे च यजमानाय चागृह् स्यात् यत्प्रत्यगे होद्रे च पत्न्यै च यजमानाय चागृह् स्यात् यदङ्गे अग्नितेज पशुभ्यश्च यजमानाय चागृह् स्यात् यदभिजुहुयात् रुद्रोऽस्य पशून् कादुकः स्यात् यन्नाभिजुहुयात् अशान्तप्रह्रियेत श्रुवस्य पुत्नेनाभेन नद्यात् मातमो मायज्ञस्तमन्मा यजमानस्तमद् नमस्ते अस्त्वायते नमो रुद्रपरायते नमो यत्र षीदसि अमुं मागिगुंशीरिते येन स्कन्दात् तं प्रहरोत् सहस्रशृङ्गो वृषभो जातवेतोः सोमपृष्ठो कृतवान् सुप्रतीकः मानो हासीन्मे दिदोने ध्वाजहाम गोपोषन्नो वीरपोषं च यच्चेति ब्रह्मणैवैनं प्रहरति सैव तदप्रायस्सिद्धिः विवाये स इन्द्रियेण वेद्यनर्त्यते यच्चाहिताग्नेरग्निर्मध्यमानो न जायते यत्रान्यं पश्येत् तदहागृत्य होतव्यो आग्नावेवाग्निहोत्रं हुदं भवति यत्रान्यं पश्येत् तदाहुत्य होतव्यम् आग्नेवेवाग्निहोत्रं हुतं भवति यद्यज्ञं यद्यन्न विन्देत् अजायागुं होतव्यम् आग्नेयिव एषा यदजा अग्नावेवास्याग्निहोत्रं हुतं भवति यजश्चतुरास्नीयात् यदजस्यास्नीयात् यामेवाग्नावाहुतिं जुहुयात् तामध्यात् तस्मादजस्य नास्यं यद्यजां न वुन्देत् ब्राह्मणस्य दक्षिणे हस्ते होतव्यम् एष वा अग्निर्वै स्वानरः यद्ब्राह्मणः अग्नावेवास्याग्निहोत्रं हुतं भवति ब्राह्मणं तु वसद्यैनावरुद्यात् यद्ब्राह्मणं वसद्या अवरुद्यात् यस्मिन्नेवाग्नावाकुतिं जुह्यात् तं भागते येन वर्धयेत् तस्मात् ब्राह्मणो वसद्यैनावरुध्यः यदि ब्राह्मणं न वुन्देत् धर्मस्थ